सरस्वती नमः। ॐ शांतं पद्मासनस्थं ससधरमुकुटं पंचवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशुमभयदं दक्षभागे वहन्तं नागं पाशं च घण्टां प्रलयहुतवहं चाङ्कुशं वामभागे नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि। महादेवं महेशानं महेश्वरं महापतिं महाशेन गुरुं वन्दे महाभयनिवारणं शुद्धस्फटिकसङ्कासं शुद्धविद्याप्रदायकं शुद्धं सच्चित्सुखानन्दं सदाशिवमहं भजे। ध्यायामि ॐ सहस्रशीर्षा पुरुषः सहस्राख्यः सहस्रपादं सभूमिं विश्वतो वृत्त्वा अत्यतिष्ठद्दशाङ्गुलं श्रीशाम्ब सदाशिवाय नमः आवाहयामि। पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यं उतामृतत्वशेषानः यदन्नेनातिरोहति श्रीशाम्ब सदाशिवाय नमः आसनं कल्पयामि। ॐ एतावानस्य महिमा अतो ज्यायागुं च पुरुषः पादोश विश्वाभूतानि त्रिपादस्यामृतं दिवि श्रीशाम्ब सदाशिवाय नमः पादारविन्दयोः पद्यं पद्यं समर्पयामि। त्रिपादौर्ध्वं उदयत्पुरुषः पादोशेहा भवात् पुनः ततो विश्वं व्यक्रामत् शासनानसने अभिं श्रीशाम्ब सदाशिवाय नमः हस्ते स्वर्घ्यमर्घ्यं समर्पयामि। तस्माद्विराडजायत विराजो अधिपुरुषः स जातो अत्यरे च तपश्चाद्भूमिर्मथो पुरः श्रीशाम्ब सदाशिवाय नमः मुखे आचमनीयमाचमनीयं समर्पयामि। अथ मूलापकर्षणस्नानम् ॐ हिरण्यवर्णासुतयः पावकाजासुजातः कश्यपो जासिन्द्रः अग्निं जागर्भं दधिरे विरूपास्तान आपसंस्यो नाभवन्तु जासां राजा वरुणो जातिमध्ये सत्यानृते अवपश्यं जनानां मधुस्तुतसुतयो जाः पावकास्तान आपसंस्यो नाभवन्तु यासां देवादिविकृण्वन्ति भक्ष्यं या अन्तरिक्षे बहुधा भवन्ति याः पृथिवीं पयसोन्दन्ति शुक्रास्तान आपसंस्यो नाभवन्तु शिवेन मा चक्षुषा पश्चतापसी वयं तनुपोपस्पृशत त्वचं मे सर्वागुं अग्निगुं रसु सदो हुवे भोमयि वर्चो बलमोजो निधत्त जदसं प्रयति रहावनलताहतिं तस्मादानद्यो नामस्थतावो नामानि सिन्धवः यत्प्रेषिता वरुणेन ताशिवं समवल्गतं तदाप्नोदिन्द्रो भोजतिस्तस्मादापोऽनुष्ठनम् अपकामगुं सन्दमाना अविवरतबोहितम् इन्द्रो वो शक्तिभिर्देवीर्तस्माद्वानामबोहितम् एको देवोऽप्यतिष्ठत्स्यन्दमाना तथावसम् उदानीषूर्महीरिति तस्मात् उदगमुच्यते आपो भद्राघृतमिदाप आसूरग्निसोमो बिभ्रत्यापरीताः तीव्रो रसो मधुकृचामरङ्गम आमा प्राणीन सह वर्तसागन्
आदित पश्याम्युत वा शृणोम्यामा घोषो गच्छति वान आशाम मन्ये भेदानो अमृतस्य तर्हि हिरण्यवर्णा अतृपं ददावह आपो हिष्टामयो भुवस्तान ऊर्जे दधातनं महीर्णाय चक्षसे यो वः शिवतमो रसस्तस्य वादयते हनहं उषतीरिव मातरः तस्मा अरङ्गमावभोजा यस्य क्षयाय जिन्वत आपो जनयथा च नहं दिवि श्रेयस्वान्तरिक्षेय तस्व पृथिव्या सम्भव ब्रह्मवर्तसमसि ब्रह्मवर्तसाय त्वा अपान् ग्रहान् गृह्णाति श्रीशाम्ब सदाशिवाय नमः मलापकर्षणस्नानं समर्पयामि ॐ पयसी सोमो मावाहयामि दधिनी वायुमावाहयामि आज्ये रविमावाहयामि क्षौद्रे विश्वान् देवानावाहयामि शर्करायां सावित्रीमावाहयामि फले रुद्रमावाहयामि आवाहितदेवताभ्यो नमः लं पृथिव्यात्मभ्य गन्धं कल्पयामि हं आकाशात्मभ्य पुष्पं कल्पयामि यं वायात्मभ्य धूपमाघ्रापयामि रं अग्न्यात्मभ्य दीपं दर्शयामि वं अमृतात्मभ्य अमृतोपहारं निवेदयामि सं सर्वात्मभ्य सर्वोपचारपूजां समर्पयामि अथ पञ्चामृतस्नानं प्रथमं क्षीरस्नानं आप्यायस्व समेतो ते विश्वतः सोमवृष्णियं भवावाजस्य संगते आप्यायस्व मदिन्तमं सोमविश्वाभिरूतिभिः भवानः स प्रतस्तमहं संते पयागुंसि समयन्तु वाजाः संवृष्णियान्नभिमातिसाहम् आप्यायमानो अमृताय सोमो दिवि स्रवागुं सुप्तमानिधि स्वम् श्रीशाम्ब सदाशिवाय नमः क्षीरेण स्नापयामि ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवस्व मां भवोद्भवाय नमः श्रीशाम्ब सदाशिवाय नमः क्षीरस्नानादनन्तरं शुद्धोदकेन स्नापयामि अथ दधिस्नानम् ॐ दधिक्राम्णो अकारिसं जिष्णोदस्वस्य वादिनः शुरभिनो मुखाकरत्प्रण आयुधुंसितारिसतम् आदधिक्राः सवसा पञ्चकृष्टिः सूर्य इव ज्योतिषापस्ततानं सहस्रसाः सतसा वाजर्वा पृणक्तु मध्वासमिमावचागुंसीं श्रीशाम्ब सदाशिवाय नमः दध्न्या स्नापयामि ॐ वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः श्रीशाम्ब सदाशिवाय नमः दधिस्नानात् अनन्तरं शुद्धोदकेन स्नापयामि अथ आज्यस्नानं शुक्रमसि ज्योतिरसि तेजोऽसि देवो वस्सवितोर्पुनात्वच्छिद्रेण पवित्रेण वशोः सूर्यस्य रश्मिभिः श्रीशाम्ब सदाशिवाय नमः आज्येन स्नापयामि ॐ अघोरेभ्योऽथ घोरेभ्यो घोर्घोर्तरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः श्रीशाम्ब सदाशिवाय नमः आज्यस्नानात् अनन्तरं शुद्धोदकेन स्नापयामि अथ मधुस्नानम् ॐ मधुवातारुतायते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्तोषधीः मधुनक्तमुतोषसी मधुमदपार्थिवपुङ्ग्रजः मधुद्यौरस्तु नः पितां मधुमान्नो वनस्पतिर्मधुमागुं अस्तु सूर्यः माध्वीर्गावो भवन्तु नहं यन्मधुनो मधव्यं परमवन्नाद्यं वीर्यम् तेनाहं मधुनो मधव्येन परमेणान्नाद्येन वीर्येण परमोर्नादो मधव्योषानीं श्रीशाम्ब सदाशिवाय नमः मधुना स्नापयामि ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्
श्री शांब सदा शिवाय नमः। मधुस्नानादनन्तरं शुद्धोदकेन स्नापयामि। अथ शर्करा स्नानम्। ओम तानः शिवाः शर्करा सन्तु सर्वाः। अग्निरेतश्चन्द्रगुं हिरण्यम् अध्यस्सम्भूतममृतं प्रजासु तत्संभरन्नुत्तरतो निधाय अतिप्रयच्छन् दुरितिन्तरेयम् स्वादुः पवस्व दिव्याय जन्मनिम् स्वादुरिन्द्राय सुहवीतु नाम्निम् स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमागुं अदाभ्यः। श्रीशाम्ब सदाशिवाय नमः। शर्करया स्नापयामि। ॐ ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। श्रीशाम्ब सदाशिवाय नमः। शर्करा स्नानात् अनन्तरं शुद्धोदकेन स्नापयामि। अथ फलस्नानम्। जाहा फलिनीर्जा अफला अपुष्पाजा सपुष्पिणीः बृहस्पति प्रसूता स्नानो मुञ्चत्पुगुङ्हसः अपैतु मृत्युरमृतं न आगन्वैवस्पतो न अभयं कृणोतु पर्णं वनस्पतेरिवाभिनशीयता गुङ्ग्रैः सत्ततान्न सचीपतिः परं मृत्योऽनुपरेहि पन्थाञ्जस्ते स्व इतरो देवयानात् चक्षुष्मते शृण्मते ते ब्रवीमि मानः प्रजा गुङ्ग्रीरीशुमोत वीरान् वातं प्राणं मनसान्मारभामहीं प्रजापतिं जो भुवनस्य गोपाः स नो मृत्योश्रायतां पात्मगुंहसो जोग्जीवाजरामसी महीम् अमुत्र भूयादध दध्यमस्य बृहस्पते अविशस्तेरमुञ्चः प्रत्योहतामस्मिना मृत्युमस्मादेवानामग्नेभि सदा सचीभिः हरिगुंहरन्दमनुयन्ति देवा विश्वशेषानं वृषभं मतीनां ब्रह्मस्वरूपमनुमेदमागादयनं मा विवधीर्विक्रमस्व शल्कैरग्निर्निन्धान उभो लोको सनेमहम् उभयोर्लोकयोरुद्धाति मृत्युं तराम्यहम् मा छिदो मृत्यो मा वधीर्मा मे बलं बिभ्रुहो मा प्रमोषीं प्रजां मा मेरीरीश आयुरुद्र नृचक्षसं त्वा हविषा विधेम मानो महन्तमुतमानो अर्धकं मान उख्यन्तमुतमान उक्षितं मानो बधीः पितरं मोतमातरं प्रिया मानस्तनुवो रुद्ररीरिषः मानस्तोकेतने मान आयुषि मानो घोषुमान अस्वेसुरीरिषः वीरान् मानो रुद्रभामितो बधीर्हविष्पन्तो नमसा विधेमते प्रजापतेन त्वदेतान्यन्यो विश्वायात प्रजापतेन त्वदेतान्यन्यो विश्वाजातानि परिता बभूवम् यत्कामास्ते जुहुमस्तन्नो अस्तु वयगुंश्यामपतयोरयीणाम् स्वस्तिदा विसस्पतिर्वृत्रः विमृधो वसीम् हरिः ॐ प्रजापतेन त्वदेतानन्यो विश्वायातानि परिता बभूव यत्कामास्ते जुहुमस्तन्नो अस्तु वयगुंश्यामपतयोरयीणाम् स्वस्तिदा विसस्पतिर्वृत्रः विमृधो वसी वृषेन्द्रः पुरेतु न स्वस्तिदा अभयङ्करः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् ऊर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ अपमृत्युमपक्षुधम् अपेतः सपथं जहि अधानो अग्न आवह रायस्वो सगुं सहस्रिणम् एते सहस्रमयुतं पाशाः मृत्योर्मर्त्याय हन्तवेम् तान् यज्ञस्य मायया सर्वानवजजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा भूर्भुवस्वः ओजो बलं ब्रह्मक्षत्रं यशो महतुं सत्यं तपो नाम रूपमृतं चक्षुश्रोत्रं मन आयुः विश्वं यशो महः समं तपो हरो भाहं यातवेदा जदिवा पावकोऽसीं वैश्वानरो जदिवा वैद्युतोऽसी सम्प्रजाभ्यो यजमानाय लोकम् ऊर्जं कुष्टिं ददद्भ्यावभृत्स्व हरिगुं हरन्तमनुयन्ति देवाः विश्वस्येशानम्
वृषभं मतीनां ब्रह्मस्वरूपमनुमेदमागातुम् अयनं मा विबधीर्विक्रमस्व मा छिदो मृत्यो मावधीः मा मे बलं विब्रुहो मा प्रमोषीः प्रजां मा मेधीरीश आयुरुग्र नृचक्षसन्त्वा हविषा विधेमं सद्यश्चकमानाय प्रवेपानाय मृत्यवेम् प्रास्मा आशा अश्रुण्वन् कामेनाजनयन् पुनः कामेन मे काम आगात हृदयाधृदयं मृत्योः यदमीषा मदः प्रियं तदेतूपमामभीं परं मृत्योरनुपरेहि पन्थां यस्ते स्वैतरो देवयानात् चक्षुष्मदे शृण्वते ते ब्रवीमि मानः प्रजा गुङ्ग्रीरीशमोत वीरान् प्रपूर्व्यं मनसा बन्धमानहं नाधमानो वृषभं च शनीनां जः प्रजानामेकराम्नानुषीणां मृत्युं जदे प्रथमजामृतस्य श्रीशाम्ब सदाशिवाय नमः फलेन स्नापयामि अथ गन्धोदकस्नानम् ॐ गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीं ईश्वरिगुं सर्वभूतानां तामिहोपह्वये श्रियं श्रीशाम्ब सदाशिवाय नमः गन्धोदकेन स्नापयामि अथ अक्षतोदकस्नानम् ॐ उपास्मै गायता नरः पवमानायेन्दवीम् अभिदेवागुं यक्षतेम् श्रीशाम्ब सदाशिवाय नमः अक्षतोदकेन स्नापयामि अथ पुष्पोदकस्नानम् ॐ आयने ते परायणे दूर्वारोहन्तु कुस्मिणीः प्रदास्य पुण्डरीकाणि समुद्रस्य गृहायिनीम् श्रीशाम्ब सदाशिवाय नमः पुष्पोदकेन स्नापयामि अथ सुवर्णोदकस्नानम् ॐ तत्सुवर्णं हिरण्यमभवत् तत्सुवर्णस्य हिरण्यस्य जन्म यैवं सुवर्णस्य हिरण्यस्य जन्म वेदं सुवर्ण आत्मना भवति श्री ॐ श्रीशाम्ब सदाशिवाय नमः सुवर्णोदकेन स्नापयामि ॐ तच्छं यो रावृणीमहे गातुं यज्ञाय गातुं यज्ञवतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शं नो अस्तु द्विपदीं सं चतुष्पदीं ॐ शान्तिः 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 अस्य रुद्रस्य प्रश्नस्य अघोरऋषिः अनुष्टुप् छन्दः शङ्कर्षणमूर्तिस्वरूपो यो सावादित्यः परमपुरुषः स एष रुद्रदेवताम् अग्निक्रतुचरमायामिष्टकायागुं सतरुद्रीयजपाभिषेकविनियोगः सकलस्य रुद्राध्ययस्य श्रीरुद्रो देवताम् एका गायत्रीछन्दः तिस्रोऽनुष्टुभः तिस्रपङ्क्तयः सप्तानुष्टुभो द्वे जगत्यौ परमिष्ठीरुषिः श्रीशाम्ब सदाशिवो देवताम् श्रीशाम्ब सदाशिव प्रीत्यर्थे जपे विनियोगः ॐ अग्निहोत्रात्मने अङ्गुष्ठाभ्यां नमः दशपूर्णमासात्मने तर्जनीभ्यां नमः चातुर्मास्यात्मने मध्यमाभ्यां नमः निरूढपशुबन्धात्मने अनामिकाभ्यां नमः ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः सर्वकृत्वात्मने करतलकरपृष्ठाभ्यां नमः अग्निहोत्रात्मने हृदयाय नमः दर्शपूर्णमासात्मने शिरसे स्वाहम् चातुर्मास्यात्मने शिखायै वसतुम् निरूढपशुबन्धात्मने कवचाय हुम् ज्योतिष्ठोमात्मने नेत्रत्रयाय वौसटुम् सर्वक्रत्वात्मने अस्त्राय फटुम् भूर्भुवः सुवरोमीति दिग्बन्धः ध्यानम्
आपातालनभस्थलान्तभुवनस् ब्रह्माण्डमाविस्फुरत् ज्योतिः स्फाटिकलिङ्गमौलिर्विलसत् पूर्णेन्दुवन्तामृतैर् अस्तोकाप्लुतमेकमीशमनिशं रुद्रानुवाकां जपम् ध्यायेतीप्सितसिद्धये ध्रुवपदं विप्रोऽभिषिञ्चेत् शिवम् ब्रह्माण्डव्याप्तदेहाभसितहिमरुचा भासमाना भुजङ्गैः कण्ठे काळाः कपर्दा कळितशशिकलाश्चण्डकोदण्डहस्ताः त्रक्षा रुद्राक्षभूषाः प्रणतभयहरा साम्भवा मूर्तिवेदाः रुद्रश्रीरुद्रसूक्तप्रकटितविभवा नः प्रयच्छन्तु सौख्यम् ॐ सं च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वश्यश्च मे जसश्च मे भगश्च मे द्रविणं च मे जन्ता च मे धर्ता च मे खेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संवित्च मे गात्रं च मे शूश्च मे प्रसूश्च मे शीलं च मे लयश्च मे ऋतं च मे अमृतं च मे अयक्ष्मं च मे अनामयश्च मे जीवातुश्च मे दीर्घायुत्वं च मे अनमित्रं च मे अभयं च मे सुगं च मे शयनं च मे शूषा च मे सुदिनं च मे ईडा देवहूर्मनुर्जज्ञनीर्बृहस्पतिरुक्तामदानि सगुं शिषद्विश्वे देवाः सूक्तवाचः पृथिवीर्मातर्मा माहिंसी मधुर्मनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासुकुं शुश्रुषेन्यां मनुषेभ्यस्तं मा देवा अवन्तु शोभायै पितरो नो मदन्तु ॐ शान्तिः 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 अथ श्रीरुद्रप्रश्नः संभवे नमः ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यवौतोत इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः यात इषुः शिवतमा शिवं बभूवते धनुः शिवासरव्यायातवतया नो रुद्रमृढयं याते रुद्रशिवातनूरघोरापापकासिनी तया नस्तनुवासन्तमया गिरिसन्ता विचाकसीं यामि शृङ्गिरिसन्तहस्ते विवर्ष्यस्तवे शिवाङ्गिरित्रतां कुरु माहिंसीः पुरुषं जगतुं शिवेन वत सात्वा गिरिसात् सावदामसीं यथा नः सर्वमिज्जगदखगुं सुमना असतुं अध्यवोचदधिवक्ता प्रथमो दैव्यो विशकुं अहीगुं च सर्वां जम्भयं सर्वास्तदातु धान्यम् असोजस्ताम्रो अरुण उत बभ्रूः सुमङ्गलम् ये चेमागुं रुद्राभितो दिक्षुस्पृता सहस्रसो वैशागुं हेणयीमहीम् असो यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नो दहार्जः उतैनं विश्वाभूतानि सदृष्टो मृडयाति नः नमो अस्तु नीलग्रीवाय सहस्राख्याय मीडुसेम् अथो ये अस्य सत्त्वानोऽहं तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तु मुभयो रात्रियोर्जां याश्च ते हस्त इषवः पराता भगवो बपम् अवतत्य धनुस्त्वगं सहस्राख्यसते सुधे निशीर्ज शल्यानामुखा शिवो नः सुमनाभवं वीज्यं धनुः कपर्दिनो विशल्यो बाणभागुं उतम् अनेसन्नस्ये सव आभूरस्य निसङ्गतिः याते हेतृमीढोस्तमहस्ते बभूवते धनुः तया स्वान् विश्वतस्तमयक्मया परिभुजम् नमस्ते अस्त्वायुधायानातताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वनिं परिते धन्वनो हेति अस्मान् दृणक्तु विश्वतः अथो य इषुधिस्तवारे अस्मन्निधिहितम् ॐ संभवे नमः ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः
Namo Hiranyavahave se nani disanjapataye namo namo vrukkebhyo harikesebhyo pashu nam pataye namo namah sastinjarayati simate pati nam pataye namo namo bablusaya vibhyadhine nanam pataye namo namo harikesayo pavitine pusthanam pataye namo namo bhavashyahe te jagatam pataye namo namo rudrayatatayine khetranam pataye namo namah suta Yagantyan, Ahatya Antya Banam Bataye Namo Namo, Rahita Yastabata Evukyan Ambataye Namo Namo Mantrini Bani Jaya, Kakyan Ambataye Namo Namo Bhuvantaye Varivaskuta, Yosadhin Ambataye Namo Namo Utsair Ghosaya Krandayate, Pati Ambataye Namo Namo Krishna Vitaya Davate Satvanam Bataye Namaham Namah Sahamanaya Nivyadhina Avyadhini Naam Padaye Namo Namah Kavuhaya Nisangini Stena Naam Padaye Namo Namo Nisangina Isudhimate Taskara Naam Padaye Namo Namo Vanchate Parivanchate Stayu Naam Padaye Namo Namo Nicherabe Paricharaya Aranya Naam Padaye Namo Namah Srukai Bhyojiga Gungsadhyo Musnatam Padaye Namo Namo Simadhyo Naktam Charadhyo Prakranta Naam Padaye Namo Nama Usnisini Giricharaya Kuruncha Naam Padaye Namo Nama Isumadhyo Dhanma Ibhyaschavo Namo Nama Atanmanibhya Pratidadhanibhyaschavo Namo Nama Ayatshadhyo Visrujadhyaschavo Namo Nama Asyadhyo Vidyadhyaschavo Namo Nama Asinebhyasayanebhyaschavo Namo Nama Swapadhyo Jagradhyaschavo Namo Nama Stishtadhyo Dhavadhyaschavo Namo Nama Sabha Svapati Bhyasabo Namo Namo Asvebhyo Asvapati Bhyasabo Namaham Nama Abhyadhini Bhyo Vividhyanti Bhyasabo Namo Namo Ugana Bhyastrugungati Bhyasabo Namo Namo Gruche Bhyo Gruchapati Bhyasabo Namo Namo Brate Bhyo Bratapati Bhyasabo Namo Namo Gane Bhyo Ganapati Bhyasabo Namo Namo Virupe Bhyo Vishwarupe Bhyasabo Namo Namo Mahabhya Kullake Bhyasabo Namo Namo Rathi Bhyo Arathe Bhyasabo Namo Namo Rathe Bhyo Rathapati Bhyasabo Namo Namo Senabhya Senani Vyastavo Namo Namah Khyatrubhya Sangrahi Trubhyastavo Namo Namah Takhyatbhyo Rathakare Vyastavo Namo Namah Kulale Vya Karmare Vyastavo Namo Namah Kunjishte Vyo Nishade Vyastavo Namo Namah Isukritbhyo Dhanmakrit Vyastavo Namo Namo Mrugayubhyasvani Vyastavo Namo Namah Swabhya Swapati Vyastavo Namah Namo Bhavaya cha Rudraya cha Namah Sarvaya cha Pasupataye cha Namo Nilgrivaya cha Sitikanthaya cha Namah Kapardini cha Vyuktakesaya cha Namah Sahasrakhyaya cha Satadhanvani cha Namo Girishaya cha Shipivishtaya cha Namo Midhustamaya cha Sumate cha Namo Rasvaya cha Vamanaya cha Namo Brihate cha Varshiyase cha Namo Vriddhaya cha Sambridhvane cha Namo Agriyaya cha Prathamaya cha Namah Asave Chajiraya cha Namah Griaya to see Viaya to Nama, Ur Miaya to Vaswanyaya to Nama, Srotasya to be Payatum. Namo Jestaya to Kanishtaya to Nama, Hapur Badaya to Paradaya to Namo, Matamaya to Apagal Baya to Namo, Jaganyaya to Budniaya to Nama, So Viaya to Patisarjaya to Namo, Jamyaya to Kemyaya to Nama, Urvarjaya to Kayaya to Namah Slokyaya Tavasanyaya cha Namo Banyaya cha Kakyaya cha Namah Sravaya cha Pratisravaya cha Namah Ashushenaya cha Surataya cha Namah Shuraya cha Vahindate cha Namo Barmini cha Barutini cha Namo Bilmini cha Kavachini cha Namah Srutaya cha Srutasenaya cha Namo Dundubhyaya Chahananyaya cha Namo Drishnavija Pramrushaya cha Namo Dhutaya cha Prahitaya cha Namo Nisangine cha Sudhimate cha Namastikne Save cha Yudhine cha Namah Swayudhaya cha Sudhanvane cha Namah Srutyaya cha Pathyaya cha Namah Katyaya cha Nityaya cha Namah Shudhyaya cha Sarasyaya cha Namo Nadyaya cha Vaishantaya cha Namah Kupyaya cha Vatyaya cha Namo Varishyaya cha Varishyaya
ಅಗ್ನಿಯಾಯ ಚ ನಮೋ, ಮೇಘ್ಯಾಯ ಚ ವಿದ್ಯುತಾಯ ಚ ನಮ, ಈಧ್ರಿಯಾಯ ಚಾತಪ್ಯಾಯ ಚ ನಮೋ, ಬಾತ್ಯಾಯ ಚ ರೇಷ್ಮಿಯಾಯ ಚ ನಮೋ, ವಾಸ್ತವ್ಯಾಯ ಚ ವಸ್ತುಪಾಯ ಚ ನಮಃ, ಸೋಮಾಯ ಚ ರುದ್ರಾಯ ಚ ನಮಸ್ತಾಮ್ರಾಯ ಚಾರುಣಾಯ ಚ ನಮಃ, ಸಂಗಾಯ ಚ ಪಶುಪತಯೇ ಚ ನಮಃ, ಉಗ್ರಾಯ ಚ ಭೀಮಾಯ ಚ ನಮೋ, ಅಗ್ರೇವಧಾಯ ಚ ದೂರೇವಧಾಯ ಚ ನಮೋ, ಹಂತ್ರೇ ಚ ಹನೀಯಸೇ ಚ ನಮೋ, ವೃಕ್ಷೇಭ್ಯೋ ಹರಿಕೇಶೇಭ್ಯ ನಮಸ್ತಾರಾಯ ನಮಃ, ಸಂಭವೇ ಚ ಮಯೋ ಭವೇ ಚ ನಮಃ, ಶಂಕರಾಯ ಚ ಮಯಸ್ಕರಾಯ ಚ ನಮಃ, ಶಿವಾಯ ಚ ಶಿವತರಾಯ ಚ ನಮಃ, ತೀರ್ಥ್ಯಾಯ ಚ ಕೂಳ್ಯಾಯ ಚ ನಮಃ, ಪಾರ್ಜ್ಯಾಯ ತಾವಾರ್ಜ್ಯಾಯ ಚ ನಮಃ, ಪ್ರತರಣಾಯ ಚೋತ್ತರಣಾಯ ಚ ನಮಃ, ಆತಾರ್ಜ್ಯಾಯ ಚಾಲಾರ್ಜ್ಯಾಯ ಚ ನಮಃ, ಸಸ್ಯಾಯ ಚ ಫೇನ್ಯಾಯ ಚ ನಮಃ, ಸಿಕತ್ಯಾಯ ಚ ಪ್ರವಾಹ್ಯಾಯ ಚ ನಮ, ಹಿರಿನ್ಯಾಯ ಚ ಪ್ರಪಥ್ಯಾಯ ಚ ನಮಃ, ಕಿಗುಂಶಿಳಾಯ ಚ ಕ್ಷಯನಾಯ ಚ ನಮಃ, ಕಪರ್ದಿನೇ ಚ ಪುಲಸ್ತಯೇ ಚ ನಮೋ, ಗೋಷ್ಠ್ಯಾಯ ಚ ಗ್ರೀಹ್ಯಾಯ ಚ ನಮಸ್ತಲ್ಭ್ಯಾಯ ಚ ಗೇಹಾಯ ಚ ನಮಃ, ಕಾಟ್ಯಾಯ ಚ ಗೌಹರೇಶಾಯ ಚ ನಮೋ, ಹೃದ್ಯಾಯ ಚ ನಿವೇಶ್ಯಾಯ ಚ ನಮಃ, ಪಗುಂಸವ್ಯಾಯ ಚ ರಜಸ್ಯಾಯ ಚ ನಮಃ, ಸುಸ್ಥ್ಯಾಯ ಚ ಹರಿತ್ಯಾಯ ಚ ನಮೋ, ಲೋಭ್ಯಾಯ ಚೋಲಭ್ಯಾಯ ಚ ನಮ, ಊರ್ಭ್ಯಾಯ ಚ ಶೂರ್ಮ್ಯಾಯ ಚ ನಮಃ, ಪರ್ಣಾಯ ಚ ಪನ್ನಸಭ್ಯಾಯ ಚ ನಮೋಪಗುರಮಾನಾಯ ಚಾಭಿಘ್ನತೇ ಚ ನಮ, ಅಖಿದ್ದತೇ ಚ ಪ್ರಖಿದ್ದತೇ ಚ ನಮ, ಕಿರಿಕೇಭ್ಯೋ ದೇವಾನಾಗುಂಹೃದಯೇಭ್ಯೋ ನಮೋ, ವೀಕ್ಷಿಣತ್ಕೇಭ್ಯೋ ನಮೋ, ವಿಚಿನ್ನತ್ಕೇಭ್ಯೋ ನಮ, ಆನಿರ್ಹತೆಭ್ಯೋ ನಮ, ಆಮೀವತ್ಕೇಭ್ಯ ದ್ರಾಪೇ ಅನ್ನಸಸ್ಪದೇ ದರಿದ್ರನೀಳಲೋಹಿತ ಏಷಾಂ ಪುರುಷಾಣಾಂ ಏಷಾಂ ಪಶೂನಾಂ ಮಾಭೇರ್ಮಾರೋ ಮೋ ಏಷಾಂ ಕಿಂಚ ನಾಮ ಮತುಂ ಯಾತೇ ರುದ್ರ ಶಿವಾತನೂ ಶಿವಾ ವಿಶ್ವಾಹ ವೇಷಜೀಂ ಶಿವಾ ರುದ್ರಸ್ಯ ವೇಷಜೀ ತಯಾ ನೋ ಮೃಡಜೀವಸೇಂ ಹಿಮಾಗುಂರುದ್ರಾಯ ತವಸೇ ಕಪರ್ದಿನೇ ಖಯದ್ವೀರಾಯ ಪ್ರವರಾಮಹೇ ಮತಿಂ ಯಥಾ ನಃ ಸಮಸದ್ವಿಪದೇ ಚತುಷ್ಪದೆ ವಿಶ್ವಂ ಪುಷ್ಟಂ ಗ್ರಾಮೇ ಅಸ್ಮಿನ್ ಅನಾತುರಂ ಮೃಡಾನೋ ರುದ್ರೋತನೋಮಯ ಸ್ಪೃಧೀ ಖಯದ್ವೀರಾಯ ನಮಸಾ ವಿಧೇಮತೇ ಯಚ್ಛಂ ಚ ಯೋಶ್ಚ ಮನುರಾಯ ದೇ ಪಿತಾ ತದಸ್ಯಾಮ ತವ ರುದ್ರ ಪ್ರಣೀತೌ ಮಾನೋ ಮಹಾಂತಮುತ ಮಾನೋ ಅರ್ಧಕಂ ಮಾನ ಉಕ್ಯಂ ತಮುತ ಮಾನ ಉಕ್ಕಿತಂ ಮಾನೋ ಬಧೀಹಿ ಪಿತರಂ ಮೋತ ಮಾತರಂ ಪ್ರಿಯಾ ಮಾನಸ್ತನುವೋ ರುದ್ರದೀರಿಸ ಮಾನಸ್ತೋಕೇತನಯ ಮಾನ ಆಯುಷಿ ಮಾನೋ ಗೋಸು ಮಾನೋ ಅಸ್ವೇಸುರೀರಿಸ ವೀರಾನ್ ಮಾನೋ ರುದ್ರಭಾಮಿತೋ ಬಧೀರ್ ಹವಿಸ್ವಂತೋ ನಮಸಾ ವಿಧೇಮತೇ ಆರಾತ್ತೆ ಗೋಘ್ನ ಉತ ಪೂರುಷಘ್ನೇ ಖಯದ್ವೀರಾಯ ಸೂಂ ನಮಸ್ನೇತೆ ಅಸ್ತು ರಕ್ಷಾತನೋ ಅಧಿತದೇವ ಗುಹ್ಯಧಾ ಚ ನಃ ಸರ್ಮಜಿವರಾಹಂ ಸ್ತುಹೀ ಸ್ತುತಂಗರ್ತ ಸದಂ ಜುಭಾನ ಮೃಗನ್ನ ಭೀಮಮುಪಹಂತಿ ಮುಗ್ರಂ ಮೃಡಾ ಚರಿತ್ರೇ ರುದ್ರಸ್ತವಾನೋ ಅನ್ಯಂತೆ ಅಸ್ವನ್ನಿವಪಂತು ಸೇನಾಹಂ ಪರಿಣೋ ರುದ್ರಸ್ಯ ಹೇತೃವೃಣಕ್ತೋ ಪರಿಪೇಶಸ್ಯ ದುರ್ಮತಿರಥಾಯೋ ಅವಸ್ಥಿರಾಮಗವದ್ಭ್ಯಸ್ತನು ಸ್ವಮೀಢ್ವಸ್ತೋಕಾಯ ತನಯಾಯ ಮೃಡಯಂ ಮೀಢೂಷ್ತಮಶಿವ ತಮಶಿವೋ ನಃ ಸುಮನಾಭವಂ ಪರಮೇ ವೃಕ್ಷ ಆಯುಧನ್ನಿಧಾಯ ಕೃತಿಂ ವಸಾನ ಆಚರತಿ ನಾಕಂ ಬಿಭ್ರರಾಗಹೀಂ ವಿಕಿರಿತ ವಿಲೋಹೀತ ನಮಸ್ತೆ ಅಸ್ತು ಭಗವಃ ಯಾಸ್ತೆ ಸಹಸ್ರಗುಂಹೇತಯನ್ಯಮಸ್ಮಿನ್ನಿವ ಪಂದುಕಾ ಸಹಸ್ರಾಣಿ ಸಹಸ್ರಧಾವಾಹುವಸ್ತವಹೇತಯ ತಾಶಾಮೀಶಾನೋ ಭಗವಃ ಪರಾಚೀನಾಮುಖಾಕೃತಿಂ ಸಹಸ್ರಾಣಿ ಸಹಸ್ರಸೋ ಯೇ ರುದ್ರ ಅಧಿಭೂಮ್ಯಾಂ ತೇಷಾಗುಂ ಸಹಸ್ರಯೋಗನೇವ ಧನ್ಮಾನಿ ತನ್ಮಸೀಂ ಅಸ್ಮಿನ್ ಮಹತ್ಯನ್ನವೇ ಅಂತರಿಕ್ಷೇ ಭವಾ ಅಧೀಂ ನೀಳಗ್ರೀವಾಸಿತಿ ಕಂಠಾಃ ಸರ್ವಾ ಅಧಃ ಕ್ಷಮಾಚರಾಃ ನೀಳಗ್ರೀವಾಸಿತಿ ಕಂಠಾ ದಿವಗುಂ ರುದ್ರ ಉಪಸ್ರಿತಾಃ ಯೇ ಬೃಕ್ಷೇಷು ಸಸ್ಪಿಂಜರಾ ನೀಳಗ್ರೀವಾ ವಿಲೋಹಿತಾಃ ಯೇ ಭೂತಾನಾಮಧಿಪತಯೋ ವಿಶಿಖಾ ಸಹ ಕಪದ್ದಿನಃ ಯನ್ನೇಷು ವಿವಿಧ್ಯಂತಿ ಪಾತ್ರೇಷು ಪಿಬತೋ ಜನಾನ್ ಯೇ ಪಥಾಂ ಪಥಿರಕ್ಷಯ ಐಲಭ್ರದಾಯ ವ್ಯೂಢಃ ಯೇ ತೀರ್ಥಾನಿ ಪ್ರಚರಂತಿ ಶೃಕಾವಂತೋ ನಿಸಂಗಿಣಃ ಯ ಏತಾವಂತಶ್ಚ ಭೂಯಾಗುಂಸಶ್ಚ ದಿಶೋ ರುದ್ರಾವಿತಸ್ಥಿರೀಂ ತೇಷಾಗುಂ ಸಹಸ್ರಯೋಜನೇವ ಧನ್ಮಾನಿ ತನ್ಮಸೀಂ ನಮೋ ರುದ್ರೇಭ್ಯೋ ದೇ ಪೃಥಿವ್ಯಾಂ ಯೇ ಅಂತರಿಕ್ಷೇ ಯೇ ದಿವಿ ಯೇ ಸಾಮನ್ನಂ ಬಾತು ವರ್ಷಮಿಷವಸ್ತೇಭ್ಯೋ ದಶ ಪ್ರಾಚೀರ್ ದಶ ದಕ್ಷಿಣ ದಶ ಪ್ರತೀಚೀ ದಶೋ ದೀಚೀ ದಶೋರ್ಧ್ವಾಸ್ತೇಭ್ಯೋ ನಮಸ್ತೇನು ಮೃಡಯಂತು
Teyam Dishma Jastana Dvesti Tambojam Vedadami Trambakam Jajamahe Sugandhim Kustivardhanam Purvarukami Babandhanam Rityor Mukshiyamam Ritatam Yorudro Agnojo Apsujo Ausadhiso Yorudravisvabhavana Vivesam Tasmai Rudrayanamo Astum Tamuspuhi Jahasvi Sudhanma Jovisvasya Kheti Vesajasyam Jakvamahe Somanasaya Rudram Namovir Deva Masuram Duvasyam Ayam me Hasto Bhagavan Ayam me Bhagavataram Ayam me Vishvabhesajo Yogung Sivabhimarsanam Yete Sahasramayutam Pasamrityor Martyaya Hantavim Tam Jagyasya Mayaya Sarvana Vajajamahim Mrityave Swaha Om Namo Bhagavate Rudraya Vishnave Mrityurme Pahim Sadasivom Om Shanti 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 Om Agna Vishnu Sadosa Sema Vardhandu Vangiraham Dunnervade Viragatam Vajaschami Prasavaschami Prayatischami Prasitischami Adhitischami Kratuschami Swarastami Shlokaschami Sravaschami Srutischami Jyotischami Shubaschami Pranaschami Apanaschami Vyanaschami Asuschami Chittamchami Adhitamchami Vachami Manaschami Chakshuschami Srotramchami Dakhyaschami Balamchami Ochaschami Sahaschami Ayuschami Jarachami Atmachami Tanochami Sarmachami Varmachami Anganichami Asthanichami Parugunsichami Sarirani Jestham Chama Adhipatyam Chami Manyuschami Bhamaschami Amaschami Ambaschami Jemachami Mahimachami Varimachami Prathimachami Varsmachami Draghuyachami Vruddhamchami Vruddhischami Satyamchami Sraddhachami Jagachami Dhanamchami Vasachami Tvisischami Kridachami Modaschami Jatamchami Janishyamanamchami Shuktam chami, sukratam chami, bittam chami, vaidyam chami, bhutam chami, bhavishyat chami, sugam chami, shupatam chamaruddham chamaruddhis chami, kluttam chami, kluttis chami, matis chami, sumatis chami, saṃ chami, mayas chami, priyam chami, nukamas chami, kamas chami, somanasat chami, Bhadram chami, Sriyas chami, Vasyas chami, Jasas chami, Bhagas chami, Dravinam chami, Janta chami, Dharta chami, Khemas chami, Dhrutis chami, Vishwam chami, Mahas chami, Sambit chami, Gyatram chami, Shush chami, Prasush chami, Shiram chami, Layas chamarutam chami, Amrutam chami, Ayaknam chami, Anamayat chami, Jeevatus chami, Dighayutvam chami, Anamitram chami, Avayam chami, Shugam chami, Shayanam chami, Shusha chami, Subinam chami, Uk chami, Sunruta chami, Payas chami, Rasas chami, Ghritam chami, Madhu chami, Sakthis chami, Sapitis chami, Krusis chami, Vrushtis chami, Jaitram chama, Odhidyam chami, Rais chami, Rayas chami, Pushtam chami, Pushtis chami, Vibhu chami, Prabhu chami, Bahu chami, Bhuyas chami, Purnam chami, Purnataram chami, Akitis chami, Puyavas chami, Arnam chami, Akshus chami, Vrihayas chami, Yavas chami, Mahasas chami, Tilas chami, Mudgas chami, Khalvas chami, Godhumas chami, Masuras chami, Priyangavas chami, Anavas chami, Shyamakas chami, Nivaras chami, Asmachami, Mritikachami, Girayaschami, Parvatachami, Sikatachami, Vanaspatayaschami, Hiranyam chami, Ayaschami, Shisham chami, Trapuschami, Shyamam chami, Loham chami, Agnischama, Apaschami, Virudhaschama, Ousadhayaschami, Krushtapachyam chami, Akrushtapachyam chami, Gramyaschami, Pasava Aranyasya, Jagina Kalpantam, Vittam chami, Vittischami, Bhutam chami, Bhutischami, Vasuchami, Vasatischami, Karmachami, Saktischami, Arthaschama, Emaschama, Itischami, Gatischami,
अग्निश्चम इन्द्रश्च मे सोमश्चम इन्द्रश्च मे सविता चम इन्द्रश्च मे सरस्वती चम इन्द्रश्च मे पूषा चम इन्द्रश्च मे बृहस्पतिश्चम इन्द्रश्च मे मित्रश्चम इन्द्रश्च मे वरुणस्तम इन्द्रश्च मे त्वष्टा चम इन्द्रश्च मे धाता चम इन्द्रश्च मे विष्णुश्चम इन्द्रश्च मे अश्विनो चम इन्द्रश्च मे मरुतस्तम इन्द्रश्च मे विश्वे चमे देवा इन्द्रश्च मे पृथिवी चम इन्द्रश्च मे अन्तरिक्षम चम इन्द्रश्च मे द्योश्चम इन्द्रश्च मे दिशश्चम इन्द्रश्च मे मूर्धा चम इन्द्रश्च मे प्रजापतिश्चम इन्द्रश्च मे अगुंसुश्च मे रश्मीश्च मे अदाभ्यश्च मे अधिपतिश्चम उपागुंसुश्च मे अन्तर्यामश्चम ऐन्द्रवायवश्च मे मैत्रावरुणस्तम आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी चम आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मृतग्रहाश्च मे अतिग्राह्यास्तम ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्पतीयाश्च मे माहेन्द्रस्तम आदित्यस्त मे सावित्रस्त मे सारस्वतस्त मे पौष्णस्त मे पात्निवतस्त मे हरियोजनस्त मे ईध्वश्च मे बर्हिश्च मे वेदिश्च मे धीष्णीयाश्च मे श्रुतश्च मे चमसाश्च मे ग्रावाणश्च मे स्वरवश्च मे उपरवाश्च मे अधिशवने च मे द्रोणकलशश्च मे वायव्यानि च मे पूतभृत्स मे आधवनीयश्च मे आग्निध्रं च मे हविद्धानं च मे गृहाश्च मे सदश्च मे पुरोडासाश्च मे पतताश्च मे अबभृतश्च मे स्वगाकारश्च मे अग्निश्चम घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे अश्वमेधश्च मे पृथिवी च मे अदितिश्च मे धितिश्च मे द्योश्च मे सर्करीरङ्गुलयो दिशश्च मे जज्ञेन कल्पन्तां मुरुक्ष मे शाम च मे स्तोमश्च मे जजुश्च मे दीख्या च मे तपश्च मे ऋतुश्च मे व्रतं च मे अहोरात्रयोर्वृष्ट्या बृहद्रथन्तरे च मे जज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रविश्च मे त्रवी च मे दित्यवाच मे दित्योही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तूर्जवाच मे तुर्जौही च मे पस्तवाच मे पस्तौही च मे उक्त्या च मे वसा चमृषभश्च मे बेहच्च मेर्वाञ्च मे धेनुश्चम आयुर्जज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां अपानो यज्ञेन कल्पतां ध्यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाग्यज्ञेन कल्पतां आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पतां एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशश्च मे षट्त्रिंशच्च मे चत्वारि विंशच्च मे चतुश्चत्वारि विंशच्च मे अष्टाचत्वारि विंशच्च मे वाजश्च प्रसवश्चाबिजश्च क्रतुश्च शुभश्च मूर्धा च व्यश्न्यश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च ईडा देवहूर्मनुर्जज्ञनिर्बृहस्पतिरुक्तावनानि सगुंसि सद्विश्वे देवाः शूक्तवाचः पृथिवीर्मातर्मामाहिंसीर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतिं देवेभ्यो वाचमुद्या सगुंसुश्रुषेन्द्यां मनुष्येवस्तं मा देवा अवन्तु शोभायै पितरो नु मदन्तु ॐ शान्तिः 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 ॐ वामदेवाय नमः स्नानं समर्पयामि ज्येष्ठाय नमः वस्त्रं समर्पयामि श्रेष्ठाय नमः उपवीतं समर्पयामि रुद्राय नमः
ఆభరణం సమర్పయామి, కాళాయ నమః గంధం సమర్పయామి, కళవికర్ణాయ నమః అక్షతాం సమర్పయామి, బళవికర్ణాయ నమః పుష్పాణి సమర్పయామి, బళాయ నమః ధూపమాఘ్రాపయామి, బళప్రమథనాయ నమః దీపం దర్శయామి, సర్వభూతదమనాయ నమః నైవేద్యం సమర్పయామి, మనోన్మనాయ నమః తాంబూలం సమర్పయామి, అఘోరాయ నమః మంగళనీరాజనం దర్శయామి, తత్పురుషాయ నమః మంత్రపుష్పం సమర్పయామి, ఈశానాయ నమః ప్రదక్షిణ నమస్కారాం సమర్పయామి, సర్వేశ్వరాయ నమః సర్వోపచార పూజాం సమర్పయామి. అథా శాస్త్రభిర్మంత్రైర్ అష్టౌ పుష్పాణి దదాతి. ఓం భవాయ దేవాయ నమః, ఓం సర్వాయ దేవాయ నమః, ఓం ఈశానాయ దేవాయ నమః, ఓం పశుపతయ దేవాయ నమః, ఓం రుద్రాయ దేవాయ నమః, ఓం ఉగ్రాయ దేవాయ నమః, ఓం భీమాయ దేవాయ నమః, ఓం మహతే దేవాయ నమః, ఓం భవస్య దేవస్య పత్నీ నమః, ఓం సర్వస్య దేవస్య పత్నీ నమః, ఓం ఈశానస్య దేవస్య పత్నీ నమః, ఓం పశుపతే దేవస్య పత్నీ నమః, ఓం రుద్రస్య దేవస్య పత్నీ నమః, ఓం ఉగ్రస్య దేవస్య పత్నీ నమః, ఓం భీమస్య దేవస్య పత్నీ నమః, ఓం మహతో దేవస్య పత్నీ నమః, ఓం భవం దేవం తర్పయామి, ఓం సర్వం దేవం తర్పయామి, ఓం ఈశానం దేవం తర్పయామి, ఓం పశుపతిం దేవం తర్పయామి, ఓం రుద్రం దేవం తర్పయామి, ఓం ఉగ్రం దేవం తర్పయామి, ఓం భీమం దేవం తర్పయామి, ఓం మహాంతం దేవం తర్పయామి, ఓం భవస్య దేవస్య పత్నీం తర్పయామి, ఓం సర్వస్య దేవస్య పత్నీం తర్పయామి, ఓం ఈశానస్య దేవస్య పత్నీం తర్పయామి, ఓం పశుపతేర్దేవస్య పత్నీం తర్పయామి, ఓం రుద్రస్య దేవస్య పత్నీం తర్పయామి, ఓం ఉగ్రస్య దేవస్య పత్నీం తర్పయామి, ఓం భీమస్య దేవస్య పత్నీం తర్పయామి, ఓం మహతో దేవస్య పత్నీం తర్పయామి ఇతి తర్పయిత్వా. ఓం ఆశాస్తేయం గజమానోషో ఆయురాశాస్తే సుప్రదాత్వమాశాస్తే సదాతవనస్యామాశాస్తే ఉత్తరాం దేవయజ్యామాశాస్తే భూయో హవిష్కరణమాశాస్తే దివ్యం ధామాశాస్తే విశ్వం ప్రియమాశాస్తే యదనేన హవిషాశాస్తే తదస్యా తద్వృద్ధ్యా తదస్మై దేవారాసంతాం తదగ్నిర్దేవో దేవేభ్యో వనతే వయమగ్నిర్మానుషాహం ఇష్టం చ వీతం చ ఉభే చ నో ద్యావా పృథివీ అగుంహసస్వాతాం ఇహ గతిర్వామస్యేదం చ నమో దేవేభ్య ఉతరతః చండీశ్వరాయ నమః నిర్మాల్యం విసృజ్య. ఓం ఓం రాజాధిరాజాయ ప్రసయ్యసాయినే నమో వయం వై శ్రవణాయ కూర్మహే సమే కామాన్ కామకామాయ మహ్యం కామేశ్వరో వై శ్రవణో దదాతు కుబేరాయ వై శ్రవణాయ మహారాజాయ నమః.
jagena jagyamaya janta deva tani dharmani tathavanyasanna tehanakam mahimanah satante yatra purve sadhyasanti devaham sadyo jatam prabadyami sadyo jatay vai namo namaham bhave bhave nati bhave bhavasvam bhavad bhavaya namaham ॐ वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽथ घोरेभ्यो घोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशान सर्वविद्यानामीश्वर सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवोम् नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतये उमापतये पशुपतये नमो नमः ॐ ऋतं सत्यं परब्रह्मपुरुषं कृष्णपिङ्गलं ऊर्ध्वरेतं विरूपाख्यं विश्वरूपाय वै नमो नमः सर्वो वै रुद्रस्तस्मै रुद्राय नमो अस्तु पुरुषो वै रुद्र सन्महो नमो नमः विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं च यत्न सर्वो हेश रुद्रस्तस्मै रुद्राय नमो अस्तु तद्रुद्राय प्रचेतसे मीढुस्तमाय तव्यसे वोचेम सतगुं हृदयं सर्वो हेश रुद्रस्तस्मै रुद्राय नमो अस्तु अनायासेन मरणं विना दैन्येन जीवनं देहि मे कृपया शम्भो त्वयि भक्तिमचञ्चलाम् ऋणरोगादिदारिद्र्य पापक्षुद्र पापक्षुदपमृत्युव भयशोकमनस्तापाः नश्यन्तु मम सर्वदा ॐ छत्रं धारयामि चामरे बीजयामि गीतं श्रावयामि नाट्यं दर्शयामि वाद्यं श्रावयामि अश्वमारोपयामि गजमारोपयामि आन्दोलिकामारोपयामि समस्तराजोपचार देवोपचार पूजाः समर्पयामि यस्य स्मृत्या च नामुक्त्या तपः पूजा क्रियादिषु न्यूनं सम्पूर्णतां जाति सद्यो वन्दे तमच्युतं मन्त्रहीनं क्रियाहीनं भक्तिहीनं महेश्वरं यत्पूजितं मया देव परिपूर्णं तदस्तु मे अनेन मया कृत ध्यान आवाहनादिपूजनेन भगवतः सर्वात्मकाः श्री शाम्ब सदा शिवदेवताः सुप्रीताः सुप्रसन्नाः वरदा भवन्तु पूजाकाले मध्ये मन्त्रतन्त्रस्वरवर्णन्यूनाधिरिक्त लोपदोषप्रायश्चितार्थं नामत्रय महामन्त्रजपं करिष्ये अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः त्रिवारम् अच्युतानन्दगोविन्देभ्यो नमः अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेजो भेषजो योगुं शिवाभिमर्शनः इति प्रसादं स्वीकृत्य ॐ अपराध सहस्राणि क्रियन्ते अहर्निशं मया दासोऽयमिति मां मत्वा क्षमस्व परमेश्वर ॐ तत्सत् ब्रह्मार्पणमस्तु श्रीशाम्ब सदाशिवाय नमः शम्भो वरदो भवतु
Om Namah Shivaya, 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 Om Namah Shivaya. Om Namah Shivaya, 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 Om Namah Shivaya. Om Namah Shivaya, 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 Om Namah Shivaya. Om Namah Parvati Padai Har Har Mahadeva Sanat Hariya.